सादृश्यं तथा सदृशम् इत्यनयोर्मध्ये भेदः न अवगतः। सादृश्यं सदृश इति अनयोर्मध्ये सादृश्यं क्लोज्नेस् अथवा कथमुच्यते रिसम्बलेन्स् इति अस्ति। तत्र नेस् तत्र तत्त्वं सादृश्यं। सदृशः अयं कश्चित् रिसम्बल्स् इत्यस्मिन् अर्थे। रिसम्बलेन्स् रिसम्बल् इति अयं भेदः। सदृशः सादृश्यम् इत्यनयोर्मध्ये भावस्य द्रव्यस्य च भेदः वर्तते। अस्तु, संदीप शाह कृपया वदतु। भवतः ध्वनिः न श्रूयते। श्रूयते वा? इदानीं श्रूयते, इदानीं श्रूयते। ओम श्री गुरुवे नमः। राम राम राम. Just wanted to understand 2-3 things. One is this chapter 2 we are dealing, so there are about 268 sutras. So we will be studying all the sutras, and what does chapter 2 actually stand for? What all things will be covered? If you can give a brief introduction to that. And lastly, that each sutra, when we study, this anuvrutti is being taken forward from the previous sutras. So that anuvrutti will be part of it, which might help in understanding. True, true, sir. अत्र अनवृत्तिः प्रदर्श्यते in every sutra slide. If I can show you here. Sorry. अत्र पश्यन्तु. You can see. अत्र अनुवृत्तेः प्रदर्शनं क्रियते. So what we show in this blue box is going to be the anuvritti. So अस्मिन् सूत्रे एतानि सूत्राणि अनुवर्तमानानि सन्ति इति. अस्य अन्वये तस्य उपयोगः क्रियते. अन्वयः अथवा सूत्रार्थे च एतेषां सर्वेषाम् उपयोगः भवति. So we have to understand according with the अन्वय also. And with the subject, if I can give you, अत्र अस्मिन् प्रथमे पादे द्वितीये पादे च in both the padas, prathama pada and in the dvitiya pada, we will be dealing with samasas. द्वितीयोऽध्यायः आदौ तावत् समासमेव वक्ति. In the first pada and also in the second pada, we will be seeing sutras which will do sutras which will be doing samasas. Then in the tritiya pada, we will be dealing with vibhaktis. कारकम् इति कृतं. तत्र प्रथमाध्यायस्य चतुर्थे पादे कारकसंज्ञा विहिता. कारकाणाम् अन्यत्र च तत्र का विभक्तिः? कर्मणि कारके का विभक्तिर्भवति? अन्येषु पदेषु उपयुक्तेषु का विभक्तिः प्रयुज्यते इत्यादिकं सर्वं तत्र तृतीयपादस्य विषयः. चतुर्थे पादे तावत् तत्र समाहारद्वन्द्वसमासस्य विषयः. अन्येऽपि च तत्र विषयाः उक्ताः सन्ति. यथा तत्र चतुर्थे पादे द्वितीयाध्यायस्य चतुर्थे पादे तावत् द्विगुरेकवचनम् इति एकवचनम् इत्युक्ते समाहारद्वन्द्वसमासस्य विषयः. तदनन्तरम् आर्धधातुकप्रकरणं मध्ये अन्ते पुनः तत्र लघु लघु प्रकरणानि उक्तानि सन्ति. सुपः अदर्शनम् इत्यादिकं सर्वम्. एवं तत्र अस्मिन् द्वितीयाध्याये अस्माभिः प्राधान्येन समासं, विभक्तिविधानम् अपि च चतुर्थे पादे अन्यानि सुप्सम्बन्धीनि सूत्राणि वयं तत्र पश्यामः इति अत्र विषयः अस्ति. अस्तु, अन्यत् किमपि प्रश्नं वक्तव्यं वा? धन्यवादः. धन्यवादः. धन्यवादः.
गिरिजा भगिनी। नमस्ते आचार्य। नमस्कारः। अत्र विभक्त्यर्थे इति केवलं सप्तम्यर्थे एव भवति वा? प्रायेण अधि तथैव इति दृष्टम्। अधि इति अव्ययं भवति, अव्ययं भवति इति कारणात्। इत्युक्ते अव्ययं सप्तम्यर्थमेव बोधयति। द्वितीयार्थं तृतीयार्थं चतुर्थ्यर्थं कुत्रापि तत्र अव्ययस्य तथा दर्शनं नास्ति। अधीति एकम् अव्ययं सप्तम्यर्थं बोधयति, अधिकरणार्थं बोधयति। अतः अनन्तरम् इति पाणिनि इति कथं वाक्यप्रयोगः भवति? वाक्यप्रयोगः द्रष्टव्यः। इत्युक्ते इति पाणिनिः इत्युक्ते अस्य कालस्य अनन्तरं पाणिनिशब्दस्य प्रादुर्भावः जातः। एतावत्पर्यन्तम् आपिशलिः, अस्मिन् काले इति पाणिनि, इति पाणिनि। पाणिनेः पूर्वं कश्चित् आपिशलिः इति आचार्यः आसीत् इति मन्यामहे, अथवा काशकृत्स्नः, आपिशलिः, अन्ये वैयाकरणाः आसन्। अस्य कालस्य अनन्तरं तावत् पाणिनिशब्दस्य प्रादुर्भावः जातः। इति पाणिनि, व्याकरणम् इति पाणिनि, व्याकरणम् इति पाणिनि जातः। पाणिनिशब्दस्य प्रादुर्भावः जातः। व्याकरणे इति पाणिनि, व्याकरणशास्त्रे व्याकरणविषये पाणिनिशब्दस्य प्रादुर्भावः जातः। व्याकरणे इति पाणिनि, इति पाणिनि व्याकरणे। उपवनम् इत्यादिकं वयं पदं प्रयोगं कुर्मः। उपवनम्, उपनगरम् इति न्यूनतमं लघुतमम् इति अर्थे तत्रापि उपनगरस्य समीपं नगरस्य समीपम् इत्येव अर्थः भवति वा? तत् पृथक् पदं वा? अन्यदेव तत्। उपवनम् इति लघुवनम् इत्यस्मिन् अर्थे उपवनम्, अथवा अत्र सादृश्यम् उत्पत्तिः भवति। अत्र सामीप्यार्थे न, अत्र सादृश्यार्थे वक्तव्यम्। वनस्य सदृशम् इदं, वनं न वनस्य सदृशं, नगरं न नगरस्य सदृशम् इदम्। इतः परं सवनं सनगरम् इति वक्तव्यम्। इतोपि सम्यक् इति वदामश्चेत् उपनगरम् इति नगरस्य लघुनगरम्, उपनगरं टौन् इत्यस्मिन् अर्थे तथा न वक्तव्यम्। अस्माभिः किं वक्तव्यं? सनगरं, नगरस्य सदृशम्। उपाध्यक्षः इत्यादिभ्यः वयं तत्र अध्यक्षस्य सादृश्यं तथैव तथैव। अनन्तरं तत्र सहरि, सादृश्यं, सदृशः इत्येतयोः अपि वाक्ये प्रयोगः कथं भवति इति वक्तुं शक्यते? सहरि भावः, अयं भावः हरेः सादृश्यम् अस्ति। हरेः सादृश्यं तत्र हरेः इत्युक्ते तत्र किं वक्तव्यं? तत्र पदार्थः न, अपि तु भावः एव। सादृश्यम् इत्यत्र सदृशस्य भावः तत्र विवक्षितः, साक्षात् सदृशः इति न, सदृशस्य भावः निस् इति। सदृशः इत्युच्यते चेत् कथं भवति वाक्ये? सदृशः यथा अत्र दृष्टम् अस्माभिः। किं दृष्टं तत्र सदृशार्थे? सखी, सख्या सदृशः, सखी। वाक्ये कथं भवति? अयं नरः सखी, सख्या सदृशः अस्ति। अथवा इयं भगिनी सखी, इयं भगिनी सखी। सप्राणम् इति वक्तुं शक्यते, प्राणसदृशः, प्राणसदृशः, सप्राणम् इति वक्तुं शक्यते, एवं वक्तुं शक्यते। अनन्तरम् एकम् अन्यत् आसीत्, इदानीं विस्मृतम्। अस्तु, धन्यवादः। One more question I have. This each sutra, when we study, is it possible to write it like, is it a Vidhi Sutra, Atidesh Sutra, Sangnya Sutra? It has been shown here. You can see here in the green box. For each of them, it will be shown here. It will be shown here. It is Vidhi Sutra. अस्मिन् स्लैड् मध्ये सूत्रसङ्ख्या, सूत्रार्थः, कस्य सूत्रस्य अर्थः अत्र प्रयुज्यते, इदं सूत्रं,
कीदृशं सूत्रमिदम् इति चेत् विधिसूत्रं, नियमसूत्रम् अथवा संज्ञासूत्रं, परिभाषासूत्रम्, अतिदेशसूत्रं सर्वम् इट् विल् बि शोन् हियर्. तदनन्तरं पदविभागः, विभक्तिप्रदर्शनम्, अर्थः, धन्यवाद. अन्वयः एव. धन्यवादः. जयराम महाभागः. नमस्ते आचार्य. नमस्कारः. प्रथमः प्रश्नः अस्ति, ह्यस्तन कक्षातः अस्ति, समर्थः पदविधिः इति सूत्रमस्ति खलु. तत्र तत्र व्याख्यानं भवता दत्तं. तत्र विग्रहवाक्यार्थाभिधाने यः शक्तः सः समर्थः. तत्र यदि केवलम् एकपदम् एव न, एकशब्दः एव न शक्तशब्दः अस्ति, यदि अनेके शब्दाः सन्ति तर्हि ये शक्ताः ते समर्थाः इति वक्तुं शक्यते. एवमेव विग्रहवाक्यम् एकम् अस्ति. विग्रहवाक्यं बोधयितुं कः शक्तः भवति? एकं पदम्, एकः शब्दः समर्थः शक्तः भवति. वाक्यस्य अर्थमेव बोधयितुं शक्तः भवति. The word which is able to राजपुरुषः इति पदम्, राजपुरुषः इति एकं पदम्, एवं वा? समस्तं पदम्. इदं पदं वाक्यस्य अर्थं बोधयितुं समर्थः अस्ति, शक्तः अस्ति. राज्ञः पुरुषः इति वाक्यस्य अर्थं बोधयितुं समर्थः अस्ति, शक्तः अस्ति राजपुरुष इति एकं पदम्. यस्य सामर्थ्यं वाक्यार्थाभिधाने अस्ति, यस्य शक्तिः वाक्यार्थाभिधाने अस्ति, तत्रैव पदकार्यं भवति, तादृशपदेषु एव पदकार्यं भवति इति सूत्रार्थः. किन्तु आचार्य, यदि वयं विग्रहं कुर्मः तर्हि एकैकपदं तत्र भवति खलु. तत्र अप्रोच् तत्र वाममार्गेण कृतमस्ति. समस्तं पदं, यु आल्रेडि हेव् अ समस्तं पदम्, इदानीं समस्तपदं सिद्धमस्ति. समस्तं पदं दृष्ट्वा इदानीं तत्र तस्य अनलैस् क्रियते, तत्र परिप्रेक्षणं क्रियते. इदं पदं किं विग्रहवाक्यं बोधयितुं समर्थः अस्ति वा, समर्थमस्ति वा? समस्तं पदम् अस्ति, तर्हि अत्र समासः अस्ति इति मन्यामः. नो चेत् इदं स्वतन्त्रं पदम् इति स्वीकर्तव्यम्, अत्र समासः न. किन्तु यदि वयं विग्रहवाक्यार्थाभिधाने यः शक्तः सः समर्थः इति यदि वयं वदामः, तत्र अस्मिन् उदाहरणे राजपुरुषः इति उदाहरणे राज्ञः पुरुषः, तत्र पुरुषः इति पदमेव शक्तः न. राज्ञार्थं कः बोधयति? राज्ञः इति राजसम्बन्धित्वं केन अभिहितं भवति? राज्ञः शब्देनैव, राजशब्देन. अयं पुरुषः किं सम्बन्धी अयम् इति चेत् राजसम्बन्धी अयम् इति वदति. अतः राज्ञः सम्बन्धः अस्ति इति राज्ञः सम्बन्धित्वं तावत् राजन् शब्देनैव खलु सिद्ध्यति. तर्हि राजन् शब्दस्य एव प्राधान्यमस्ति वा? न, उभयोः प्राधान्यं. समस्ते पदे, समस्ते कृते प्राधान्यं, नाम क्रियायोगः पुरुषशब्दस्य एव भवति. राजपुरुषः धावति इति, राजपुरुषो धावति. इदानीं धावनक्रियां कः करोति? राजा करोति वा पुरुषः करोति वा? एतत् पुरुषः एव करोति. राजा न धावति. राजसम्बन्धी अयं पुरुषः धावति. क्रियायोगे तावत् पुरुषस्य प्राधान्यमस्ति. तु उभयोरपि पदयोः विग्रहवाक्यार्थाभिधाने सामर्थ्यमस्ति. विग्रहवाक्यं राज्ञः पुरुषः इति विग्रहवाक्यं. वाक्यस्य यः अर्थः, तस्य अभिधातुं, तस्य अर्थस्य अभिधातुं राजपुरुष इति पदं समर्थमस्ति. एकपदमेव, समस्तपदम्.
समस्तं पदं तर्हि विग्रहवाक्यार्थाभिधाने समर्थम्। तर्हि तादृशपदेषु एव समासः स्वीकर्तव्यः। तर्हि समस्तपदमेव शक्तपदम् अस्ति वा? न न न तत्र सामर्थ्यं तत्र सामर्थ्यमपि अस्ति। सामर्थ्यम् उभयत्र अस्ति। राज्ञः पुरुषः अनयोर्मध्ये कश्चन आकाङ्क्षादि सर्वं सामर्थ्यम् उच्यते। परस्परं सङ्गतार्थता सम्बद्धार्थता एतत् सर्वमस्ति, एवं वा? इदानीं यदि विग्रहवाक्यं समस्तं पदं राजपुरुषः इति, राजपुरुषः इति पदं देवस्य आलयः इति अर्थं बोधयितुं शक्यते वा? न खलु। देवस्य आलयः इति विग्रहवाक्यं, समस्तं पदं राजपुरुषः इति। राजपुरुषः इति पदं समस्तं पदं कस्य अर्थस्य बोधकमस्ति? राज्ञः पुरुषः इति अर्थस्य बोधकमस्ति। देवस्य आलयः इत्यस्य असमर्थः, एवं वा? सत्यं। तदेव उच्यते, यस्य विग्रहवाक्यं राज्ञः पुरुषः इति विग्रहवाक्यं, तस्य अर्थस्य बोधकं यत् पदमस्ति, तत्र अर्थबोधने समर्थः यदस्ति, तर्हि राजपुरुषः इति तत्र समासः भवतु, तत्रैव पदकार्यं भवतु। तत्र विग्रहवाक्यार्थाभिधाने यः समर्थः भवति तत्रैव पदकार्यं भवतु। यदि राज्ञः पुरुषः इति विग्रहवाक्यमस्ति मनसि, तम् अर्थं बोधयितुं यः शक्तः भवति राजपुरुषः, तत्रैव पदकार्यं भवतु, सु इत्यादीनाम् उत्पत्तिर्भवतु, अन्यत्र न इति सूत्रकारस्य आशयः। विग्रहवाक्यं किमपि अस्ति मनसि, किमिति? राज्ञः पुरुषः इति। विग्रहवाक्यार्थं बोधयितुं कः शब्दः समर्थः? देवालयशब्दः समर्थः नास्ति, राजपुरुषशब्दः समर्थः अस्ति। तर्हि तत्र पदकार्यं भवतु इति। तर्हि तत्र समर्थः पदविधिः इति पदसम्बन्धी विधिः। पदसम्बन्धी विधिः नाम पदस्य एव विधिः इति। न पदसम्बन्धी विधिः किं? सुबुत्पत्तिः, कारक, कारकं सर्वं पदसम्बन्धी विधिः। स्वरः, स्वरविधानं, कारक विभक्तीनां विधानम् इत्यादिकं सर्वं पदसम्बन्धी विधिः। अथवा पदयोः मध्ये समासः, पदयोर्मध्ये समासः, सुबन्तं पदं, तिङन्तं पदं, तदेव। अन्तिम यत् समस्तपदस्य इति अस्ति वा? न अथवा एकैकपदस्य? पदसम्बन्धी कार्यं, पदानां संयोगः वा, अथवा पदस्य अनन्तरं विभक्तीनाम् उत्पत्तिर्वा, एतत् सर्वं पदसम्बन्धी कार्यं। समासः इत्युक्ते संक्षेपः, संयोगः क्रियते, कंडेन्सिंग क्रियते खलु। पदसम्बन्धी कार्यं क्रियते, सम्बद्धस्य पदस्य अनन्तरं विभक्तीनाम् उत्पत्तिः क्रियते, तदपि पदकार्यमेव खलु। राजपुरुषम् इत्यत्र द्वितीया विभक्तिः, राजपुरुषेण तृतीया विभक्तिः। अयं तृतीया विभक्तिः किं सम्बन्धी अस्ति? राजपुरुष इति समस्तपदसम्बन्धी अस्ति। तत्रैव कार्यं भवतु, अन्यत्र न। विग्रहवाक्यं किमपि अस्ति मनसि, किं? राज्ञः पुरुषः इति विग्रहवाक्यम्। अस्य अर्थस्य बोधने यः कश्चित् समर्थः अस्ति चेत्, कः समर्थः? राजपुरुषः इति पदम्, इति शब्दः समर्थः अस्ति। तत्रैव पदकार्यं भवति इति वदति सूत्रकारः। इत्युक्ते सूत्रकारस्य चिन्तनं कथमस्ति? लोके शब्दान् पश्यति सः, तस्य एंटर् इन्टु पाणिनिस् मैंड ब्रेन, तत्र कथं पश्यति? सर्वत्र शब्दान् पश्यति, इतस्ततः सर्वत्र शब्दान् पश्यति सः। क्वचित् वाक्यमपि अस्ति, क्वचित् वाक्यसदृशम् एकैकं पदं, राजपुरुष, देवालय, सूर्योदय इत्यपि पश्यति सः। सूर्य इति शब्दमपि पश्यति, उदय शब्दमपि पश्यति, सूर्योदय इत्यपि शब्दं पश्यति। इदानीं सूर्योदय इति शब्दस्य कुत्र प्रयोगः कर्तव्यः? कस्मिन् अर्थे प्रयोगः कर्तव्यः? देवस्य आलयः इति प्रयोगे सूर्योदयः शब्दस्य प्रयोगः कर्तव्यो वा, राज्ञः पुरुषः इति सन्दर्भे
देवालयः शब्दः प्रयोक्तव्यो वा, कुत्र प्रयोक्तव्यः, सूर्योदयशब्दस्य प्रयोगः कुत्र कर्तव्यः? सूर्यस्य उदयः हाँ, इत्येव। सूर्यस्य उदयः इत्यस्मिन् इति वाक्यस्य अभिधाने यः समर्थः तत्र अस्य शब्दस्य प्रयोगः कर्तव्यः इति चिन्तयति। पदकार्यं कुत्र कर्तव्यम्? एतादृश पदकार्यं समर्थे सति समर्थाश्रितं भवतु। पदकार्यं पदसम्बन्धी कार्यं समर्थाश्रितं भवतु। विग्रहवाक्यार्थाभिधाने यत् पदं समर्थं तत्र पदकार्यम् इति चिन्तयति। अपि च अद्यतन कक्षातः एकः प्रश्नः अस्ति। यत्र यत्र एकम् उदाहरणं वदामि। सकुटुम्बम् इति पदमस्ति। कुटुम्बेन सह इति एव अर्थः। किन्तु कुटुम्बेन कुटुम्बैः सह इत्यपि वक्तुं शक्यते, बहुवचने अपि वक्तुं शक्यते किल? कर्तुं शक्यते। अत्र समासे कश्चन अग्रे अग्रे स्फुटं भवति। इदानीं राजपुरुषः इति अस्ति। राजपुरुषः, अत्र अयं राजसम्बन्धी पुरुषः। किं राजानां पुरुषो वा, राजयोः पुरुषो वा, एकस्य राज्ञः पुरुषो वा कः इति अर्थः तत्र स्फुटतया न ज्ञायते, तद् वक्तव्यं भवति। अत्रापि इदानीं सादृश्यम् इत्यादिकम् अव्ययं यदस्ति, अव्ययीभावसमासे अव्ययं प्रधानं भवति, एवं वा? विभक्ति, समीप, समृद्धि इत्यादीनां तत्र प्राधान्यं भवति। पूर्वपदप्रधानो अव्ययीभावसमासः इति उच्यते। इदानीम् उपकुम्भम् अथवा उपकृष्णम् इत्यत्र तत्र द्वयोः कृष्णयोः समीपं वा, बहूनां कृष्णानां समीपं वा, तत्र सामीप्यं प्रधानं, समीपम् इति प्रधानं भवति। कुटुम्बैः सह इति वा, कुटुम्बेन अथवा कुटुम्बेन सह इति वा, कुटुम्बाभ्यां सह इति वा, तत्र सह इति प्रधानं। सामीप्यं सदृशं तदेव। पदे तु रथानां पश्चात् अथवा रथस्य पश्चात् इत्यपि वक्तुं शक्यते। किमपि वक्तुं, रथस्य पश्चात्, रथानां पश्चात् उभयं साधु। तत्र पश्चात् तत्र भ्रमः जायते। प्रसङ्गात् ज्ञातव्यः, प्रसङ्गात्। अस्तु अस्तु, इदानीं दिलीपस्य रथः गच्छति। दिलीपस्य रथः गच्छति कुत्र? आश्रमं गच्छति। वसिष्ठाश्रमं गच्छति दिलीपः। तस्य पश्चात् सेना अपि गच्छति। अत्र प्रसङ्गात् किं जानीमः वयम्? एकः एव रथः अत्र अग्रे वर्तते, सेना तावत् अनुगच्छति, अनुरथं सेना। अत्र रथस्य पश्चात् इत्येव अर्थः। युद्धे तत्र रथानां पश्चात् इत्येव वक्तव्यं। कश्चित् युद्धप्रसङ्गः अस्ति कुरुक्षेत्रे, कुरुक्षेत्रस्य प्रसङ्गः वर्ण्यते, तत्र रथानां पश्चात् इति वक्तव्यं, प्रसङ्गम् आधृत्य। अस्तु अस्तु। अपि च भवता उक्तं यत्र अनन्तपदम् अस्ति, उदाहरणं भगवतः समीपम् इति उदाहरणे उपभगवत् इति भवति वा? उपभगवत्, भगवत् इति नपुंसकलिङ्गरूपं जायते। धन्यवादः। अस्तु, धन्यवादः। कला श्रीनिवासन्। नमस्ते महोदय। नमस्कारः। अधिहरि इति सप्तम्यन्त रूपम् इति उक्तः। अन्य विभक्तिषु न, तथा नास्ति, लोके तथा नास्ति, व्यवहारः नास्ति। केवलं सप्तमी विभक्तौ एव तत्र अधिशब्दस्य प्रयोगः अस्ति। चतुर्थ्यर्थे, पञ्चम्यर्थे, तृतीयार्थे अव्ययं नास्ति, केवलं सप्तम्यर्थे एव। अस्तु महोदय, धन्यवादः। धन्यवादः। कृष्णकुमार।
गणपतिस्वामी इति अस्ति। महोदय नमस्कारः। तत्र राज्ञः पुरुषः इत्यत्र किमर्थं षष्टिरेव उपयोक्तव्यः इति न अवगच्छामि। तत्र राज्ञः पुरुषः इति तत्र पञ्चमी अपि उपयोक्तुं शक्यते वा? शक्यते, परन्तु राजपुरुषः इति पदं तावत् राज्ञात् निःसृतः अथवा राज्ञः निःसृतः अयम् इत्यस्मिन् अर्थे न युज्यते। राजपुरुष इति श्रवणमात्रेण राजपुरुषः इति समस्तपदं कस्य विग्रहवाक्यार्थस्य बोधकम् अस्ति इति चेत् तृतीयान्तस्य, चतुर्थ्यन्तस्य, पञ्चम्यन्तस्य अर्थस्य बोधकं नास्ति, षष्ठ्यर्थस्य एव बोधकमस्ति। तत्र किं व्यतीतम् इति लोकमेव प्रमाणम्, अथवा शब्दशक्तिः प्रमाणं। शब्दस्य स एव शक्तिः। इदानीं पुस्तकम् इति उक्तं चेत् तर्हि अस्य एव ज्ञानं भवति, अस्य ज्ञानं न भवति। पुस्तकं किमर्थमेवं? शब्दस्य शक्तिरेव। तत्र किमपि सूत्रमस्ति वा इति चिन्तितवान्। शब्दस्य शक्तिः स्वाभाविकी। राजपुरुषः इति श्रवणम् इति शब्दस्य श्रवणमात्रेण अयं पुरुषः राजसम्बन्धी इत्येव अर्थः बुध्यते। अन्यः राज्ञा पुरुषः, राज्ञा साधितः पुरुषः तथा न। अथवा राज्ञी अथवा समीपतः तथा किमपि नास्ति, तथा न। एवमेव सूर्योदयः अपि खलु, सूर्येण उदयः, सूर्येण उदितः तथा न भवति। तथा नास्ति। अस्तु अस्तु, सूर्यस्यैव उदयः इति। अस्तु अस्तु, धन्यवादः। अस्तु, अत्र कक्षामहं परिसमापयामि। एकः संशयः अपि अस्ति अत्र। अनुरथम् इति उदाहरणे रथस्य अथवा रथानां पश्चात् इति उक्तं। भार्यायाः पश्चात् इति उदाहरणे अनुभार्यम् इति भवति वा? अनुभार्यम् इति भवति, नपुंसकं न। नपुंसकम् अनुभार्यं, भार्यायाः पश्चात् इति अनुभार्यम् इति भवति। यतोहि यथा निर्मक्षिकम् इति यथा भवति, अतिनिद्रम् इति यथा भवति, तद्वत् अतिभार्यम् अतो अनुभार्यम् इत्येव भवति। अस्तु, धन्यवादः। धन्यवादः।